पाठ 11 पर्यायः विपर्ययाः च। पर्यायः। हे रमे, अद्य उत्सवे तव जननी आगमिष्यति। आम्, मम अम्बा आगच्छति। किं तव पिता आगमिष्यति? न, मम जनकः तु अत्र न अस्ति। यहाँ माँ के लिए जननी अम्बा पदों का प्रयोग हुआ है और पिता के लिए पिता जनकः पदों का। ये वस्तुतः समान अर्थ प्रकट करने के कारण पर्यायवाची शब्द हैं। इस प्रकार हम कह सकते हैं कि समान अर्थ को बताने वाले सभी शब्द पर्यायवाची कहलाते हैं। संस्कृत विश्व की समृद्ध भाषा है, अतः इसमें एक शब्द के लिए अनेक शब्द प्रयुक्त होते हैं। अधिकांशतः किसी पद के पर्यायवाची पद समान लिंग के ही होते हैं, लेकिन कभी कभी अपवाद भी होता है, जैसे उद्यानम, उपवनम नपुंसक लिंग होते हैं, जबकि इनका पर्याय वाटिका स्त्रीलिंग होता है। आइए अब कुछ अन्य शब्दों के पर्यायवाची पढ़ें। अंधकारः, तमः तिमिरः, आकाशः, नभः गगनः, सूर्यः, रविः दिवाकरः, नदी आपगा सरिता, अश्वः घोटकः तुरंगः, नेत्रं नयनं लोचनम्, चंद्रः शशिः चंद्रमाः इंदुः, पक्षी खगः खेचरः विहगः, जलं नीरं सलिलम् उदकम्, मेघः घनः वारिदः, वस्त्रं वसनं चीरम्, दुग्धं पयः क्षीरम्, छात्रः विद्यार्थी शिक्षार्थी, वह्निः अग्निः अनलः, चेष्टा प्रयत्नः प्रयासः, सागरः जलधिः रत्नाकरः, सिंहः मृगपतिः मृगेन्द्रः, मयूरः मेहप्रियः शिखण्डी, सर्पः अहिः भुजङ्गः, विद्युत् तडित् चञ्चला, सुन्दरः मञ्जु मञ्जुलः, अध्यापकः शिक्षकः गुरुः, धनं द्रविणं वित्तम्, अमृतं पीयूषं सुधा, निरन्तरं सततं नितराम् अनवरत, शुभेच्छा शुभाशंसा शुभकामना, शीघ्रं त्वरितं सत्वर क्षिप्रम्, वायुः पवनः समीरः, नृपः भूपः भूपतिः, पटुः दक्षः प्रवीणः, भालं मस्तकं ललाटं, खलः दुष्टः दुर्जनः, निर्झरः प्रपातः वारिप्रवाहः, पाषाणं प्रस्तरम् अश्मन्, रश्मिः मयूखः किरणः करः, सः साकं सार्धम्, ऊर्मिः तरङ्गं वीचिः, शत्रुः अरिः रिपुः, नर्तनं नृत्यं लास्यम्, मत्स्यः मीनः झषः, मङ्गलं कल्याणं भद्रं, सुगन्धः सुवासः सुरभिः, आकाशः व्योमः गगनः अम्बरः, वानरः मर्कटः कपिः। विपर्ययाः। दिवा निशा, जयः पराजयः। ऊपर दिए गए दिवा निशा और जयः पराजयः एक दूसरे के ठीक विपरीत अर्थ का बोध करा रहे हैं। ऐसे ही पदों को विपर्याय पद कहते हैं। इस प्रकार उल्टा अर्थ देने वाले शब्द विपर्याय कहे जाते हैं। आइए विपर्याय शब्दों के कुछ उदाहरण देखते हैं। सत्यम असत्यम, सबलः निर्बलः, प्रकाशः अंधकारः, धर्मः अधर्मः, प्रसन्नः अप्रसन्नः अथवा दुखित, सुलभः दुर्लभः, ज्ञानम् अज्ञानम्, लाभः हानिः, इच्छा अनिच्छा, क्रोधः विनोदः, कीर्तिः अपकीर्तिः, समीपे दूरे, लाभः अलाभः, सर्वदा यदा कदा, शोकः अशोकः, दृश्यम् अदृश्यम्, सहितं रहितं, मूढः चतुरः, चेतनः अचेतनः, रक्षकः भक्षकः, पवित्रम् अपवित्रम्, दानवः
मानवः। पृष्ठतः अग्रतः असाध्यं साध्यं। निर्गतः आगतः। आदानं प्रदानं। शुभम् अशुभम्। नवीनं पुरातनं। न्यायः अन्यायः। खाद्यम् अखाद्यम्। पूर्णः अपूर्णः। उदयः अस्तः। पक्षः विपक्षः। विवेकः अविवेकः। सिद्धिः असिद्धिः। सूर्योदयः सूर्यास्तः। सज्जनः दुर्जनः। नय आनय। न्यूनः पर्याप्तः। सम्मानं तिरस्कारं। कोलाहलः शान्तिः। दिनकरः निशाकरः। मतम् अमतं। सरलः वक्रः। श्वेतः कृष्णः। कोमला परुषा। ह्रासः विकासः। उन्नतिः अवनतिः। स्वकीया परकीया। उपरि अधः। ध्यातव्यम्। पर्याय या विपर्यय पदयुग्मों की विभक्तियां एवं वचन समान होते हैं। यदा कदा पर्याय और विपर्यय पदों के लिंग भिन्न भिन्न होते हैं। प्रयोग के स्तर पर यदा कदा पर्याय पदों में अर्थ भिन्नता होती है।